बोलिए भगवान परशुराम की जय। बोलिए रेणुकानंदन भगवान परशुराम की जय। जी हां भक्तों, हम एक और ऐसा प्रभावशाली मंत्र, कल्याणकारी मंत्र आपके लिए लेकर आए हैं जो आपके किसी भी प्रकार की भूत प्रेत बाधाओं से आपको मुक्ति दिलाने वाला है। यह बहुत ही प्रभावशाली मंत्र है भक्तों। यदि आपको लगता है कि किसी प्रकार की ऊपरी का, किसी प्रकार की प्रेत बाधा से, किसी प्रकार की भूत बाधा से आप बाधित हैं और उसने आपको रोक रखा है, आप उससे मुक्ति चाहते हैं, आप उससे छुटकारा चाहते हैं, तो भक्तों आपसे निवेदन है कि कृपा करके हमारे द्वारा बताए गए इस भगवान परशुराम जी के मंत्र को आप मात्र 21 बार श्रवण कीजिएगा। स्नान आदि करने के पश्चात भगवान परशुराम जी की मूर्ति सामने रखकर और ध्यान लगाकर आप हमारे इस मंत्र को सुनिएगा। बारंबार लगातार सुनने से आपके हृदय में भगवान परशुराम जी का वास हो जाएगा। आपका शरीर धीरे धीरे वज्र के समान होता चला जाएगा और किसी भी प्रकार की भूत प्रेत बाधा आपको कोई कष्ट नहीं पहुंचा पाएगी। उनका नाश हो जाएगा, उनसे आपको मुक्ति प्राप्त होगी। आइए भक्तों बताते हैं ये कल्याणकारी मंत्र जो भगवान परशुराम जी का है। भूत प्रेत पिशाचाधराव्रतम शूलपाणिनम आवाहये क्षेत्रपालम कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधराव्रतम शूलपाणिनम आवाहये क्षेत्रपालम कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधराव्रतम शूलपाणिनम आवाहये क्षेत्रपालम कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधराव्रतम शूलपाणिनम आवाहये क्षेत्रपालम कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधराव्रतम शूलपाणिनम आवाहये क्षेत्रपालम कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधराव्रतम शूलपाणिनम आवाहये क्षेत्रपालम कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधराव्रतम शूलपाणिनम आवाहये क्षेत्रपालम कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधराव्रतम शूलपाणिनम आवाहये क्षेत्रपालम कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधराव्रतम शूलपाणिनम। आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम्। आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं। कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतम शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतम शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतम शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतम शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतम शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतम शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतम शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतम शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतम शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतम शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतम शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतम शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतम शूलपाणिनम्। आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनं आवाहये क्षेत्रपालं कर्मण्यस्मिन् सुखाय नः। भूत। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। भूत प्रेत पिशाचाधिरावतं शूलपाणिनम् आवाहये क्षेत्रपालं कर्मण्यस्मन सुखाय नः। जी भक्तों, ये वो प्रभावशाली मंत्र है, ये वो कल्याणकारी मंत्र है जिसके 21 बार सुनने मात्र से आपके कष्ट धीरे धीरे दूर हो जाएंगे। आप पर किसी भी प्रकार की बाधा, प्रेत बाधा, मुटकरनी या कुछ भी किसी ने करा रखा होगा जो आप सोचते हैं वो सब दूर हो जाएगा, ये निश्चित जान लीजिएगा। और मन से, हृदय से, स्नेह के साथ बोलते रहिएगा। भगवान परशुराम जी की जय।